ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टाविंशतितमं दशकम्। अमृतमथने कालकूटाद्युत्पत्तिवर्णनम्। लक्ष्मी स्वयंवरवर्णनम्। अमृतोत्पत्तिवर्णनम् च। गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम्। अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम्। विमथत्सु सुरासुरेषु जाता सुरभिस्तामृषिशून्यधास्त्रधामन्। हयरत्नमभूदथेफरत्नम् द्युतरुश्चाप्सरसः सुरेषु तानि। जगदीश भवत्परा तदानीम् कमनीया कमला बभूव देवी। अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः। त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यतारीत्। सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन्। अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीम् मणिकुण्डलपीतचेलहारप्रमुखैस्ताममरादयोन्बभूषन्। वर्णस्रजमात्तभृङ्गनादाम् दधती सा कुचकुम्भमन्दयानाम्। पदशिञ्जितमञ्जुनूपुरा त्वाम् कलितौ व्रीलविलासमाससाद। गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान्। अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला। पुरसा तरसा ममानिथैनाम् भुवनानाम् जननीमनन्यभावाम्। त्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम्। अतिमोहन विभ्रमात् तदानीम् मदयन्ती खलु वारुणी निरागात्। तमसः पदवीमदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः। तरुणाम्बुदसुन्दरस्तदा त्वम् ननु धन्वन्तरिरुत्थितोऽम्बुराशेः। अमृतम् कलशे वहन् कराभ्याम् अखिलार्तिम् हरमारुतालयेश। इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनम् चेति अष्टाविंशतितमम् दशकम् समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते।